पृथिव्यां पायोखधे खुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तो मह्यम् आकारेखां जिष्णोरसस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंखितोऽवस्थान ऊर्जे दधातन महेरघोरापापेक्ति सिन्धवः मार्ध्वेर्नः सन्तोखदेः मधुनक्तमुतोख भवन्तु नः सूर्ये सन्तगुं समाहितं मा अपागुं नद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पञ्चधासो देशे भवसरितेन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वानिक्ष्मादमुच्यत विशल्यो बाणवान् उत अलेसन्स्य जायिखव आभुरस्य निखङ्गनो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् नतस्रभवनानि विश्वाजो देवेभ्यः पूजयामि महादेवाय नमः नाभिं पूजयामि आवरण पूजन ओम हरे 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 महादेव कर में श्रेष्ठ कमंडल चक्र त्रिशूल धरता